प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्ता स्मरे नित्यम् आयुष्कामार्धसिद्धये प्रथमं वक्रतुण्डञ्च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं षष्ठं विकटमेव च सप्तमं विघ्नराजञ्च धूम्रवर्णं तथाष्टकं नवमं बालचन्द्रञ्च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्तु यः पटेन्नरः न च विघ्नभयं तस्या सर्वसिद्धिकरं परम् इत्यार्थी लभते पुत्रार्थी लभते पुत्रान् मोक्षाद्धि लभते गतिम् जपेत् गणपति षट्विमासहि फलं लभे संवस्तरेण सिद्धिं च लभते नात्र संशयः पे तस्य विद्यावे सः गणेशस्य प्रसादतः इति श्रीनारदपुराणि वेङ्कटनाशन नाम गणेशद्वादसनं स्तोत्रम् जाकरात्मोदकं सदा विमुक्तिसाधकम् कलाधरावकं सकं विलासिलोक्य नायकविकनायकं विनाशिते भदैत्यकं न तासु भासुभाषितं नवामितं विनायकं न ते तरातिभीकरं नवोदितार्कभास्वरम् न मत्सुरारिनिर्जरं न काधिकापदुद्धरं सुरेश्वरं निधिश्वरं गजेश्वरं गणेश्वरं महेश्वरं तवाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवत्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करो मिभारम् चनाक्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वशर्वपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणं नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्त हीनमन्तरायन्त हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेतदं तं विचिन्तयामि सन्ततम् महागणेशपञ्चरत्नमातरेण युव प्रजल्प प्रजल्पति प्रभादति हृदि स्मरं गणेश्वजन् अरोगतामदोषतं सुसाहितिं सुपुच्यतां समाहितायुरस्तभूतिमभ्युपैति सूचि

लम्बोदरं पद्मदणे निविष्णुं ब्रह्मादिदेवैः परिसेव्यमानम् सिद्धैर्युतं तं प्रणमामि देवम् सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितफलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु त्रिपुरस्य वधात् पूर्वं सिंहुना सम्यगर्चितः सदैव पुत्रः ऋणनाशं करोतु मे हिरण्यकस्य पादीनं वधार्थे विष्णुनार्चितः सदैव पुत्रः ऋणनाशं करोतु मे महिषस्य